नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र दुर्गा आदौ प्रमुखार्ताः। अमेरिकादेशीय राष्ट्रपति निर्वाचनाय प्रचारणम् अन्तिमघट्टे अस्ति। डेमोक्रेटिक स्थानार्थी कमला हारिस् तथा रिपब्लिकन स्थानार्थी डोनाल्ड ट्रम्प च स्वीयशक्तिकेन्द्रेषु अग्रे गच्छति। गासायां लेबनन् देशे च एकस्मिन् अवसरे आक्रमणं कृत्वा इस्रायेल हिज्बुल्लायाः शक्तिकेन्द्रेषु प्रवृत्ते आक्रमणे 14 जनाः मृतवन्तः आसन्। दीपानाम् उत्सवाय सिद्धतां कृत्वा रामजन्मभूमि अयोध्या लघुदीपावलिदिने अद्य सरयूनद्याः तीरे 28 लक्षं दीपः प्रज्वलयति। वार्ताः विस्तरेण। अमेरिकादेशीय राष्ट्रपति निर्वाचनाय प्रचारणम् अन्तिमघट्टे अस्ति। डेमोक्रेटिक स्थानार्थी कमला हारिस् तथा रिपब्लिकन स्थानार्थी डोनाल्ड ट्रम्प च स्वीयशक्तिकेन्द्रेषु अग्रे गच्छति। कोटिचतुष्टयं जनाः पूर्वमेव स्वीयसम्मतिदानं कृतवन्तः आसन्। स्विङ्ग् स्टेट् इति निश्चिते 7 स्थानेषु उत्तमरीत्या प्रचारणं प्रचलति। विभिन्न स्थानेषु द्वयोः स्थानार्थियोः अग्रे आगच्छति। रिपब्लिक् दल स्थानार्थी डोनाल्ड ट्रम्प जॉर्जिया केन्द्रीकृतप्रवर्तनं शक्तमकरोत्। आरिज़ोना नेवाडा इत्येतेषु प्रदेशेषु निर्वाचनप्रचारणं प्रचलति। स्विङ्ग् राष्ट्राः निर्वाचनविजये भागधेयं निर्णयम् अकरोत्। जॉर्जिया मिशिगन् आरिज़ोना नेवाडा समावेशित 7 स्विङ्ग् राष्ट्रयोः आसीत्। निर्वाचनप्रचारणं स्वाधीनम् अकरोत्। स्थानार्थिजनाः संवादं प्रचलति। अमेरिकायाः 200 वर्ष आभ्यन्तरे पृष्ठतः प्रचलिष्यति कमला हारिस् इति आरोपणः ट्रम्प व्यक्तेत्। ट्रम्प महोदयः प्रतिकारं कर्तुं सिद्धता करोति इति कमला हारिस् व्यक्तमकरोत्। अनधिकृतजनाः निष्कासिताः भविष्यति इति ट्रम्प व्यक्तेत्। गर्भाचित्रनियम समावेशित चर्चाविषये अकरोत्। एतद् आभ्यन्तरे 4 कोटि जनाः मतदानं कृतवन्तः। नवम्बर् मासे 5 दिनाङ्के निर्वाचनं प्रचलिष्यति। वार्तादलं जनम्। गासायां लेबनन् देशे च एकस्मिन् अवसरे आक्रमणं कृत्वा इस्रायेल हिज्बुल्लायाः शक्तिकेन्द्रेषु प्रवृत्ते आक्रमणे 14 जनाः मृतवन्तः आसन्। गासायां समस्तकेन्द्रे इस्रायेल राष्ट्रेण आक्रमणम् अभवत्। लेबनन् देशे हिज्बुल्लायाः केन्द्रेषु शक्तिरीत्या सैनिकविन्यासं प्रचलति। गासा प्रदेशे गान्सूनस् नगरे शक्तव्योमाक्रमणं प्रचलति। आतङ्कवादिनः स्थानानां लक्ष्यं कृत्वा आक्रमणं। साधारणजनाः आघातं न भवति इति कारणेन सिद्धतां कृत्वा एव आक्रमणम् अकरोत् इति इस्रायेल व्यक्तेत्। एतद् समये दक्षिण लेबनन् देशे अतिशक्त आक्रमणम् इस्रायेल प्रचलति। 14 जनाः आक्रमणं मृताः, 15 जनाः परीक्षिताम् अभवत् इति सूचना। लेबनन् देशे विभिन्न सुरङ्गाः एव अधिक आयुधशेखरणं परिदृष्टुम् आसीत्। पूर्वसमये लेबनन् देशे सीसन् इति आक्रमणं प्रचलति। 8 जनाः मृताः, 37 जनाः परीक्षिताम् अभवत्। दक्षिण लेबनन् देशे पूर्णतया सैनिकानां विन्यासम् अकरोत्। शक्तकरयुद्धसमये आसीत् लेबनन् इस्रायेल देशेन सिद्धतां करोति। वार्तादलं जनम्। अफ्गानिस्तान देशे स्त्रीजनैः उच्चशब्देन कुरान् पारायणं न कुर्वन्तु इति तालिबान् सर्वकारः निश्चयम् अकरोत्। अन्यस्त्रीजनैः श्रोतुं शक्यमान शब्देन महिलाः कुरान् न पठेत्। तक्बीर् करणेन अपि स्त्रीजनानां निरोधः विद्यमाने साहचर्ये कुरान् अपि तत्र बाधकमस्ति इति तालिबान् सर्वकारस्य व्याख्यानम्। अफ्गानिस्तान देशे मतप्रबोधन मन्त्रालये निर्देशं प्रदत्ताः। तक्बीर् करणे इति महिलाजनानां निरोधनं वर्तते। समान कुरान् अन्यजनैः श्रोतुं शक्यमान शब्दं वायना कर्तुं न शक्यते। समीपे अन्यमहिलाजनाः आगच्छन् काले कुरान् पारायणं निःशब्दम् अकरोत् इति निर्देशे अवदत्। गीतालापनम् अतिरिच्य महिलाजनानां प्रतिबन्धितराष्ट्राः तालिबान् वर्ण अफ्गानिस्तान्। महिलाजनानां शब्दं बहिः न आगच्छति इति प्राकृत
ഇസ്ലാം വിശ്വാസം നിദേശം അഫ്ഗാൻ മന്ത്രി മുഹമ്മദ് ഖാലിദ് ഫാനിഫ് ഏതത് വിഷയെ വ്യക്തം അകരോത് ഇതി നിദേശം വിശ്വാസഃ ജനാവകാശ സംഘടന പ്രക്രമവിരുദ്ധരംഗേ പ്രവിഷ്ടാः महिलाः जनाः അഭിപ്രായം സ്വാന്തം ന ആനയിതും പ്രാകൃത വിശ്വാസം ആധുനികലോകെ പ്രചരതി കിമിതി പ്രത്യുത്തരം ദാതവ്യമിതി ആഗോളതലെ ഉന്നീതം ആസീത് വാർത്താതളം ജനം दीपानाम् उत्सवाय सिद्धतां कृत्वा रामजन्मभूमि अयोध्या लघुदीपावलिदिने अद्य सरयू नद्याः तीरे 28 लक्षं दीपः प्रोज्ज्वलयति प्राणप्रतिष्ठायाः परं प्रथमदीपावलि आघोषं कर्तुं भक्तलक्षाः अयोध्यां प्रति आगच्छन्ति नद्याः पञ्चपञ्चाशत् निस्रायणीषु 28 लक्षदीपानां ज्वलनम् ऐतिह्यं भवति प्राणप्रतिष्ठायाः परम् अयोध्यां प्रदर्श्यमान दीपावली विश्वाभिलोककारणाय उत्तरप्रदेशस्य योगी आदित्यनाथ सर्वकारः निश्चितः 300 स्वयं सेवकेषु 2,000 दीपप्रज्वालनं निवर्तं निर्वहिष्यन्ति 80 मृत् दीपाः प्रत्येक स्वास्तिकचिह्नं निर्मास्यति स्वास्तिक निर्माणाय 15 स्वयंसेवकाः नियुक्ताः सन्ति अन्येभ्यः सेवनेषु प्रवेशनं नास्ति नियुक्तेभ्यः गणवेशम् अभिज्ञानपत्राणि QR कोड अङ्कित शिरस्त्राणि च प्रदत्तानि सन्ति कार्बन् बहिर्गमन लोपं कृत्वा वातावरणमलिनीकरणं निवारयितुं प्रत्येकं सज्जीकृताः दीपाः उपयुज्यन्ते उत्सववेलायाम् अयोध्यायां परिसरे च सुरक्षाव्यवस्थां सुदृढाम् अकरोत् अयोध्यां प्रति उपमार्गाः कीलिताः सन्ति परिसरे निवासन्तानां पट्टिका रक्षकपक्षे वर्तते दीपोत्सवस्य अङ्गताय भगवान् श्रीरामचन्द्रस्य सुप्रधाननिमिषाः समाधार्य 18 दृश्याविष्काराणि प्रकाशितानि सन्ति लेसर् ड्रोन् सौण्ड् प्रदर्शिन्याः च सङ्घटितानि सन्ति मन्दिरे भक्तजनप्रवाहम् इत्यतः प्रथमदिनाङ्के अर्धरात्रपर्यन्तं दर्शनं भवति 500 वर्षाणां परं भगवतां श्रीरामेण साकम् अयोध्यां समाचरन् दीपावली सविशेषं भवति इति प्रधानमन्त्री नरेन्द्रमोदी संसूचयत् वार्तादलं जनम् जनरल इलेक्ट्रिक कंपनी विभागाय विशेष निकुतिं कृत्वा भारतं तेजस् विमानस्य यन्त्रभागस्य प्रापणे कालविलम्बः अभवत् तस्मादेव अयं विशेषनिकुतिः F404 IN20 नामक यन्त्रभागस्य प्रापणे कालतामसं सञ्जातमासीत् GE नामक यन्त्रभागं स्थापयित्वा तेजस् विमानं 24-2000 मार्च मासे बहिः आनयितुं पद्धतिः कृता आसीत् परिस्थितिसौहृद विमानानां यन्त्रभागनिर्माणाय आसीत् धारणा प्रधानमन्त्रिणः अमेरिका सन्दर्शनमध्ये आसीत् पूर्व उक्त कम्पनी विभागेन धारणा निर्माणं यन्त्रभागस्य प्रापणस्य विलम्बकारणेन हिन्दुस्तान एरोनॉटिकल लिमिटेड विभागाय बाधिता समागता आसीत् आयुष्मान भारत पद्धति द्वारा 70 वयः उपरि विद्यमानेभ्यः सौजन्यचिकित्सां कर्तुं विमुखतां प्रदर्शिता दहली सर्वकारं विरुद्ध्य भारतीय जनता दलं न्यायालयं प्रति अधिष्ठि सर्वकारः वयोजनान् परिहासयति इति भारतीय जनता दलेन आरोपेत दहली सर्वकारस्य जनविरुद्धप्रक्रमं विरुद्ध्य भाजपा दहली घटकं प्रत्यक्षसमरं करोति 70 वर्षाणि आयुः अधीतेभ्यः जनेभ्यः 5 लक्षं रूप्यकाणां निश्शुल्कचिकित्सां विधीयन् आयुष्मान भारत पद्धति संचालनाय देहली सर्वकारः विमुखाः जाताः परं BJP नियमसङ्घर्षाः करोति देहलीस्थ आरोग्यरङ्गव्यवस्थाः व्यतिक्रामिताः सन्ति इति BJP डेल्ही घटकमध्यक्षः वीरेन्द्र सचदेव अवदत् प्रजाहितपद्धतीनां संचालने विमुखता न अंगीक्रियते इति महाशयाः प्रस्तौत् माननीय प्रधानमंत्री हर वरिष्ठ जन को 5 लाख रुपए सालाना देना चाहते हैं अपने इलाज के लिए अपने घुटने बदलवा लीजिए कोई बीमारी है उसको इलाज करा लीजिए अपने बच्चों पे आश्रित मत रहिए क्यों क्योंकि उनका बेटा उनका सेवक माननीय प्रधानमंत्री उनके पीछे खड़े हैं पूरे देश में ये स्कीम चलेगी लेकिन दिल्ली में नहीं चलेगी क्योंकि दिल्ली का मुख्यमंत्री